नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम्। ऋतं वञ्चमि सत्यं वञ्चमि अवत्वमां हववत्कारम् अवस्रोधारम् अवधातारम् अवधातारम् अवानुचानुमवशिष्यम् अवप्रच्छार्थात् अवपुरस्तात् अवोत्तरोत्थात् अवदक्षिणाथात् अवचोर्ध्वाथात् अवद्वाराथात् सर्वतो मां पायि पायि समन्तात् त्वां वाङ्मयस्थं चिन्मया त्वमानन्दमयस्थं ब्रह्ममया त्वं सच्चिदानन्दद्वितीयोऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्थो जायते सर्वं जगदिदं तत्तस्तिष्ठते सर्वं जगदिदं त्वहिलहिमेषति सर्वं जगदिदं त्वहि प्रथेति त्वं भूमिरापो नलो नीलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः त्वं वक्षस्त्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मत्वं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरो। गणादिं पूर्वमुच्चार्यं वर्णादिं तदनन्तरम् अनुस्वारा परतरा अर्धेन्दुलसितं तारेण रुद्धं एतत्तव मनुष्यरूपं गकारा पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारच्छन्तरूपं बिन्दुरुत्तररूपं नादासन्धानं संहिता सन्धिः शैषा गणेशविद्या गणकऋषिः निच्छद्गायत्री छन्दः गणपतिर्देवता। ॐ घं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रदं च वरदं हस्ते भ्रीमानं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तान्दं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टाद्यो प्रकृते पुरुषात् परम्। एवं ध्यायति यो नित्यं सह योगी योगिनां वरः। नमो राधापतये नमो गणपतये नमः प्रथमप्रदहे नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं कर्वावहे तेजस्विनावधीतमस्तु महाविद्वेषावहे। ॐ शान्ति शान्ति शान्तिः।